पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् हरिः ओम श्री गुरुभ्यो नमः हरिः ओम श्रीकृष्णाय परमात्मने नमः। श्रीकृष्णाय परमात्मने नमः। श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता अथ प्रथमोऽध्यायः। अथ प्रथमोऽध्यायः। अर्जुन विषादयोगः। अर्जुन विषादयोगः। श्लोक नंबर 16। अनंत विजयं राजा अनंत विजयं राजा कुन्तिपुत्रो युधिष्ठिरः कुन्तिपुत्रो युधिष्ठिरः नकुलः सहदेवश्च नकुलः सहदेवश्च सुघोषमणिपुष्पकौ सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः काश्यश्च परमेश्वासः शिखण्डी च महारथः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च दृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः सौभद्रश्च महाबाहुः शङ्खान् दध्मुः पृथक् पृथक् सङ्गान् दद्मुः पृथक् पृथक् सघोषोधार्तराष्ट्राणाम् सघोषोदार्धराष्ट्राणाम् हृदयानि व्यदारयत् हृदयानि व्यदारयत् नभश्च पृथिवीं चैव नमश्च पृथिवीं चैव तुमुलो व्यनुनादयन् तुमुलो व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा अत व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः दार्धराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् ऋषिकेशं तदा वाक्यम् इदमाह महीपते इदमाह महीपते। धन्यवादः भगिनी, धन्यवादः महोदय। धन्यवादः। नमस्ते। इदानीं वयं पुस्तकं स्वीकुर्मः। अद्य षष्ठः पाठः। कृपया सर्वे पुस्तकं स्वीकुर्वन्तु, वयं पठामः। अद्य अपि हलन्तशब्दानां विषये एव पाठः। हलन्तशब्दानां पाठः षष्ठपाठे समाप्तः भवति। अग्रे अन्यबिन्दुविषये पाठः भवति। अद्य हलन्तशब्दानां विषये पाठः समाप्तः भवति।
अस्तु अहं पठामि। न विकम्पितुम् अर्हसि, न विकम्पितुम् अर्हसि, कम्पनं कर्तुं न अर्हसि, सर्वं भगवद्गीतातः उद्धृत पदम्। अस्तु, अलन्तशब्दाः सप्तसु विभक्तिषु, सप्तविभक्तीनाम् अत्र प्रयोगः भवति इति अर्थे लिखितमस्ति। एतां कथाम् उच्चैः पठत अवगच्छत च। कस्मिंश्चित् राज्ये कश्चन राजा आसीत्। अत्र यानि पदानि सुलभपदानि सन्ति, वाक्यमपि अत्यन्तं सामान्यवाक्यं, तत्र अधिक विश्लेषणं न आवश्यकं। केवलम् अत्र राजा एक हलन्तपदं, राजन् प्रातिपदिकं, राजा। सः नीतिमान् शास्त्रविद् धार्मिकश्च आसीत्। सः कः? सः राजा, सः नीतिमान् आसीत्। नीतिमत् प्रातिपदिकं, नीतिमान् प्रथमाविभक्ति एकवचनं। सः शास्त्रविद् अपि आसीत्, शास्त्रविद् प्रातिपदिकं, तदेव शास्त्रविद् प्रथमाविभक्ति। सः धार्मिकः अपि आसीत्। तस्य यशः सर्वत्र प्रसृतम् आसीत्। यशः, यशस् प्रातिपदिकं, यशः, तस्य यशः, पुनः तद् प्रथमाविभक्ति एकवचनं। तस्य प्रसृतमिति सर्वत्र प्रचारः जातः, सर्वे जानन्ति इति अर्थे प्रसृतः। अनन्तरं प्रसृतं, प्रसृतः, प्रसृता, प्रसृतं। तस्य कञ्चन मन्त्री अपि आसीत्। मन्त्री पुल्लिङ्ग, मन्त्रिन् पुल्लिङ्ग प्रातिपदिकं, तदेव मन्त्री भवति, अतः मन्त्री प्रथमाविभक्ति एकवचनं। तस्य कञ्चन मन्त्री। अनन्तरं सः विद्वान्, विवेकी, श्रद्धावान् च आसीत्। कः? मन्त्री। मन्त्री विद्वान्, पुनः विद्वस् शब्दः, प्रथमाविभक्ति एकवचनं विद्वान्। विवेकी, विवेकिन् शब्दः प्रथमाविभक्ति एकवचने पुल्लिङ्गे विवेकी भवति। अनन्तरं श्रद्धावान्, यस्य श्रद्धा अस्ति सः श्रद्धावान्, प्रातिपदिकं श्रद्धावत्, श्रद्धावान् प्रथमाविभक्ति एकवचनं श्रद्धावान्, तस्य श्रद्धा अस्ति। तादृशः मन्त्री आसीत्। ज्ञानिनः तस्य उपदेशम् अनुसृत्य राजा राज्यं पालयति स्म। यदा स्म प्रयोगं भवति तदा वयं जानीमः तद् भूतकालं सूचयति। पालयति लट् रूपं, स्म योजयामः चेत् तद् भूतकाल सूचनां ददाति। ज्ञानिनः, ज्ञानिन् प्रातिपदिकं, ज्ञानिनः षष्ठी एकवचनं, पुल्लिङ्ग प्रातिपदिकं ज्ञानिन्। अत्र पुल्लिङ्ग मध्ये एतद् अत्र उपयोगः कृतः अस्ति, तेन कारणेन मन्त्री इति कारणात्। ज्ञानिनः तस्य उपदेशम् अनुसृत्य राजा राज्यं पालयति स्म, रक्षणं करोति स्म। तस्य प्रजाजनाः गुणिनः, धर्मिष्ठाः, कर्मशूराः च आसन्। गुणिनः, गुणी, गुणिनौ, गुणिनः नकारान्त प्रातिपदिकं पुल्लिङ्ग गुणिनः। अनन्तरं धर्मिष्ठाः, धर्मनिष्ठाः, अनन्तरं कर्मशूराः, धर्म आचरन्ति, अनन्तरं कार्यशीलाः, कर्मशूराः इत्युक्ते सम्यक् कार्यं कुर्वन्ति, तादृशाः आसन्। अनन्तरं कृषकाः, कृषिकार्यं कुर्वन्ति किल, ते एव कृषकाः। वणिजः, वणिक्, वणिज, वणिजः, ये वाणिज्यं कुर्वन्ति ते वणिजः। भिषजः, भिषक्, भिषजौ, भिषजः, भिषजः इत्युक्ते वैद्याः। अतः सर्वं प्रथमाविभक्ति बहुवचने सन्ति पदानि। भिषजः। शिल्पिनः, शिल्पिन् प्रातिपदिकं शिल्पी, शिल्पिनः, शिल्पकार्यं करोति सः, शिल्पिनः ते। कुविन्दाः, कुविन्दः इत्युक्ते ये वस्त्राणि वपन्ति ते, वीवर्स् इति आङ्ग्लभाषायां वदामः किल, ते कुविन्दाः। चर्मकराः, चर्मकराः ये पादरक्षां कुर्वन्ति तादृशाः चर्मकार्यं कुर्वन्ति ते चर्मकराः। सर्वेपि
तन्तुवायः इति अपि वक्तुं शक्नुमः किल समानपदमेव। आम् आम् कुविन्दाः इत्युक्ते तन्तुवायाः कुविन्दः तन्तुवायः सर्वेपि धर्म अनुसारेण निज कर्माणि निर्व्याजं निर्वहन्ति स्म ते कार्यं कुर्वन्ति सर्वे किन्तु निर्व्याजम् इत्युक्ते व्याजरहितं व्याजः इत्युक्ते कपटरहित व्यापारः सर्वे व्यवहारः अपि कपटरहित व्यवहारः आसीत् तेषाम् अत एव सर्वसम्पदा अनुगृहीतम् आसीत् तत् राज्यं सर्वे धर्मम् अनुचरन्ति इति कारणात् धर्मिष्ठाः इति कारणात् तत्र राज्यमपि सम्यक् आसीत् सर्वसम्पदा अनुगृहीता आसीत् राज्यम् इति कारणात् अनुगृहीतम् आसीत् सरितः सरांसि च जलपूर्णानि भवन्ति स्म सरित् सरित् इति नदी सरित् सरितौ सरितः अत्र बहुवचने प्रथमा विभक्ति बहुवचने सरितः नमस्ते महोदय सॉरी क्षम्यतां सर्वसम्पदा तृतीया वा कुत्र संपदा सर्वसम्पदा तृतीया अस्तु धन्यवादः संपत् सर्वसम्पद् प्रातिपदिकम् अतः सर्वसम्पदा संपदा समस्तपदं तृतीया एकवचनं सरांसि सरसि सरसि सरांसि सरांसि जलाशयाः बृहत् सरसि अमृतसरस् मानसरोवर सरस् इति वदामः सरस् सरांसि च जलपूर्णानि भवन्ति स्म इति भूतकालसूचना भवति तत्र फलपूर्णेषु शाकिषु पक्षिणः महत्या मुदा विहरन्ति स्म अत्र फलपूर्णेषु शाकिषु शाकिन् प्रातिपदिकं शाकी प्रथमा विभक्ति एकवचनं शाकी इत्युक्ते वृक्षः शाकाः अस्य सन्ति इति शाकिन् अथवा शाकी पुल्लिङ्गपदं प्रथमा विभक्ति एकवचने शाकी भवति इदानीम् अत्र शाकिषु सप्तमी बहुवचनं शाकिषु इत्युक्ते वृक्षेषु फलपूर्णेषु वृक्षेषु पक्षिणः महत्या मुदा पक्षिणः पक्षी पक्षिन् प्रातिपदिकं पक्षी पुल्लिङ्गे एकवचनं पक्षी प्रथमा विभक्ति एकवचनं पक्षी पक्षी पक्षिणौ पक्षिणः महत्या महत्या तृतीया विभक्ति एकवचनं मुदा मुद् आनन्द मुदा तदपि तृतीया एकवचनं मुद् प्रातिपदिकं मुदा विहरन्ति स्म सन्तोषम् अनुभवन्ति विहरन्ति स्म कः अर्थः अत्र वृक्षेषु पक्षिणः सन्तोषेण जीवन्ति स्म सर्वदिशः अपि जनाः तत् राज्यम् आगच्छन्ति स्म सर्वदिक्षु जनाः आगच्छन्ति केन कारणेन अत्र सम्पत् अस्ति सम्यक् अस्ति राज्यं राजा अपि सम्यक् अस्ति मन्त्री अपि सम्यक् अस्ति निर्वहणं सम्यक् अस्ति इति कारणात् सर्वदिशतः जनाः आगच्छन्ति स्म सर्वं भूतकाले अस्ति पाठः किन्तु स्म प्रयोगमपि भवतु इति कारणात् तत्र स्म उपयुज्य अत्र रचितमस्ति लेखः ते तत्र रम्याणि भवनानि निर्माय तृप्तमनसा निवसन्ति स्म उत्तमभवनानि ते निर्माणं कृतवन्तः ये जनाः आगताः अनन्तरं तृप्तमनसा मनसि तृप्तिः आसीत् तृप्तमनसा तृतीया विभक्ति तृप्तमनस् प्रातिपदिकं तदेव तृप्तमनसा तृतीया एकवचनं निवसन्ति स्म अतः कदाचित् शत्रुः युद्धार्थम् आगतवान्
इदानीं कष्टकालः, शत्रुः आगतवान्, आक्रमणं कृतवान्। अकस्मात् प्रवृत्ते युद्धे अयं राजा पराजितः अभवत्। अयं राजा इदं शब्दस्य प्रथमाविभक्ति एकवचनं पुल्लिङ्गे अयम्, अयं बालकः, अयं राजा पुल्लिङ्गे अयं राजा पराजितः जातः, शत्रोः जयः जातः। सः अतः किम् अभवत्? सः राजा मन्त्रिणा साकं, साकम् इत्युक्ते सः, मन्त्रिणा साकं कथञ्चित् नगरं परित्यज्य किञ्चन वनं प्राप्तवान्। अत्र यदा सः अथवा साकं भवति तदा तृतीयाविभक्ति भवति, अतः एव मन्त्रिणा साकं, मन्त्रिणा साकम् अथवा मन्त्रिणा सह, सः समीपे वनं गतवान्। तेन कारणेन इदानीं सः पराजितः, शत्रोः आक्रमणं जातम्, इदानीं तत्र सः वासं कर्तुं न शक्नोति। कण्टकयुक्तेषु पतिषु अश्मसु वा पादरक्षां विना सञ्चलितुम् अक्षमः सः क्षुधया पिपासया च पीडितः कस्यचित् सरसगतीरे उपविष्टवान्। दीर्घवाक्यं, किन्तु विषयः तु गभीरः किमपि नास्ति। कण्टयुक्तेषु, कण्टकं, कण्टकम् इत्युक्ते मुळ्, कण्टकयुक्तेषु पतिषु, पतिन् प्रातिपदिकं मार्गः, पुल्लिङ्ग प्रातिपदिकं, पतिषु मार्गेषु, अश्मसु, अश्मन् शिलाखण्डः, अश्मसु शिलाखण्डेषु वा पादरक्षां विना सञ्चलितुम् अक्षमः सः। एषः तु राजा, सः सामान्यतया ईदृशमार्गेषु न गच्छति एव, रथे गच्छति। इदानीम् अत्र कण्टकयुक्तमार्गः, तत्र गमनं कष्टं भवति, पुनः अत्र बहु शिलाखण्डाः सन्ति, अतः अत्र तस्य कष्टमस्ति, अक्षमः, सः ओढुं न शक्नोति, अक्षमः। अनन्तरं क्षुधया, क्षुधया अत्र बुभुक्षया, क्षुद् प्रातिपदिकं, क्षुधया तृतीयाविभक्ति, क्षुधया पिपासया, पिपासा, पिपासा वयं जानीमः, जलम् आवश्यकं, जलस्य इच्छा, पिपासया च पीडितः सः राजा कस्यचित् सरसगतीरे उपविष्टवान्। घोरायाम् आपदि अपि आत्मनः हितं परित्यज्य अनुगतं मन्त्रिणं दृष्ट्वा अश्रूणि मुञ्चन् सः अवदत्। कः अवदत्? राजा अवदत्। अत्र घोरायाम् आपदि अपि आत्मनः हितं परित्यज्य मन्त्रिणा, अतः सः मन्त्री सामान्यः न, बहु कष्टम् अस्ति, तेन महाराजेन सह अत्र वनम् आगन्तव्यम् इति किमपि नास्ति, तथापि सः सामान्य आपद् न, घोर आपद्, आपद् मध्ये इदानीं राज्यं पतितम्, इदानीं महाराजः अपि आपद् मध्ये अस्ति, अनन्तरं मन्त्री अपि आपद् मध्ये पतति, कारणम् एक गभीरवने वासः, भविष्यत्काले किं भविष्यति इति ज्ञानं नास्ति, अतः घोरायाम् आपदि अपि, अस्मिन् सन्दर्भे अपि स्वस्य आत्मनः इत्युक्ते स्वस्य हितं परित्यज्य अनुगतं मन्त्रिणं दृष्ट्वा, मन्त्री अल, मन्त्रिणं दृष्ट्वा महाराजः अथवा राजा अश्रूणि मुञ्चन्, अश्रूणि मुञ्चन् सः अवदत्। कः अवदत्? राजा अवदत्। भो मन्त्रिन्, मन्त्री प्रातिपदिकम्, अत्र सम्बोधने मन्त्रिन्, मम राज्यं नष्टम्, सर्वाः सम्पदः नष्टाः। सम्पद्, सम्पदः बहुवचनं, प्रथमाविभक्ति, सर्वाः स्त्रीलिङ्गपदम् इति कारणात् सर्वाः, सर्वाः सम्पदः नष्टाः, महत् कष्टम् आपतितं, कष्टं सामान्य कष्टं न, महत् कष्टम् आपतितम्, इतः परम् अहं जीवितुं न इच्छामि, कथमपि मरिष्यामि एव इति राजा दुःखेन उक्तवान्। इतः परं न जीवामि,
तावत् दुःखं मनसि आसीत्। दीनं विलपन्तं राजानं दृष्ट्वा मन्त्री तं सान्त्वयन् उक्तवान्। अत्र शत्रुपदं सान्त्वयन्, सान्त्ववचनानि उक्त्वा सान्त्वयन् मन्त्री उक्तवान्। अनन्तरं तद् पूर्वं किञ्चित् अस्ति। कम् उक्तवान्? राजानम् उक्तवान्। तद् राजन्, तस्य द्वितीयविभक्ति एकवचनं राजानं, राजन् प्रातिपदिकं। कीदृशं राजानं? विलपन्तं राजानं। विलपत तदपि शत्रु विलपन् अस्ति। विलपणम् इति किमपि दुःखं भवति चेत् जनाः किं कुर्वन्ति? विलपनं कुर्वन्ति। तदेव रोदनं कुर्वन्ति, किमपि किमपि वदन्ति, एतत् सर्वं विलपनं। विलपन्तं राजानं, शत्रु विलपन्तं राजानं दृष्ट्वा मन्त्री तं सान्त्वयन् उक्तवान्। राजन् अलं दुःखेन। इदानीम् अलं भवति चेत् निषेधार्थे तृतीया विभक्ति वयं पूर्वं दृष्टवन्तः। अतः अलं दुःखेन, इतः परं दुःखं मास्तु। राज्यं विनष्टम् इति भवान् मा चिन्तयतु। राज्यं नष्टं, विनष्टम् अथवा नष्टम् इति न चिन्तयतु। धीमन्तः गते शोकं न कुर्वन्ति। धीमन्तः, धीमान् धीमन्तौ धीमन्तः, बुद्धिमान् बुद्धिमन्तौ बुद्धिमन्तः। गते यत् गतं, गते शोकं न कुर्वन्ति। गतः तो गतः एव। ते वर्तमानमेव चिन्तयन्ति। इदानीं किं चलति? तेषाम् अवधानं चिन्तनं सर्वं वर्तमानकाले एव भवति। भूतकालविषये तेषां चिन्तनं न भवति। यत् गतं तत् गतमेव। परिश्रमेण कर्मणा ते अभीष्टं साधयन्ति। के? अत्र धीमन्तः, धीमन्तः साधयन्ति। कथं साधयन्ति? परिश्रमेण साधयन्ति, कर्मणा साधयन्ति। परिश्रमेण कर्मणा अभीष्टं यत् यत् इष्टं तत् सर्वं ते साधयन्ति। अभीष्टं साधयन्ति। अतः दुःखार्थः मा भवतु। अर्थः दुःख, अर्थः दुःखार्थः। अर्थः इत्युक्ते पीडितः। भवान् दुःखेन पीडितः न भवतु इति। अर्थः इत्युक्ते अफ्लिक्टेड् इत्यर्थे, पीडितः इत्यर्थे न भवतु। विनष्टस्य राज्यस्य पुनः प्राप्तये उपायं चिन्तयाव। चिन्तयाव, आवां चिन्तयाव। लोट्। विनष्टस्य यत् राज्यं नष्टं जातं तस्य पुनः प्राप्त्यर्थं किं करणीयमिति वयं चिन्तयामः। यः अस्माकं शत्रुः राजा अस्ति तस्यापि वैरिणः वर्तन्ते। इदानीम् अस्माकं शत्रुः, इदानीं येन अस्माकं राज्यस्य उपरि आक्रमणं कृतं, इदानीम् अस्माकं राज्यम् अपहृतं, सः तु अस्माकं शत्रुः एव। किन्तु तस्यपि शत्रवः भवन्ति एव। वैरिणः इत्युक्ते शत्रवः, शत्रवः भवन्ति एव निश्चयेन। तैः वैरिभिः सख्यं विधाय, तैः तस्य शत्रुभिः वयं सख्यं मैत्रीभावं प्रकट्य सख्यं विधाय पुनरपि युद्धं करिष्यामः। ते अस्माकं साहाय्यं कुर्वन्ति किल, कारणं ते वैरिणः तस्य। अतः एकसन्धिं कुर्मः, तदनन्तरं मिलित्वा वयं युद्धं कुर्मः। नष्टं राज्यं पुनः न लप्स्यते इति कः अत्र निश्चयः? आत्मनेपदी क्रियापदम् अत्र पुनः अत्र अस्ति किल, लप्स्यते, लप्यते, लप्स्यते, लप्स्येते, लप्स्यन्ते इति कः अत्र निश्चयः? अस्माकं राज्यं पुनः अस्माकं कृते न मिलति इति कः निश्चयः? मिलति एव, प्रयत्नं कुर्मः चेत् मिलति एव इति अर्थे अत्र वाक्यं रचितमस्ति। भगवतः कृपया, ईश्वरस्य कृपया भवान् राज्यं, सम्पदः, यशश्च विना विलम्बं
प्राप्स्यति भवान् शीघ्रमेव प्राप्नोति किं किं प्राप्नोति राज्यं अनन्तरं सम्पद् यशः सर्वं भवान् प्राप्नोति चिन्तां मा करोतु इति मन्त्री महाराजम् उक्तवान् अथवा राजानम् उक्तवान् अत्र पश्यतु महाराज इति वदामः चेत् तत्र तद् हलन्तशब्दः न तद् अजन्तशब्दः भवति रामवत् भवति महाराजः रामशब्दवत् किन्तु राजा इति वदामः चेत् हलन्तशब्दः अतः राजन् अतः भिन्नरीत्या तेषां रूपाणि भवन्ति यदा राजन् शब्दस्य पूर्वं किमपि पदं वयं योजयामः समस्तपदं भवति चेत् तदनन्तरं तद् अजन्तपदमेव भवति देवराजः योगराजः कृष्णराजः कृष्णराजा अशुद्धं योगराजा अशुद्धं देवराजा अशुद्धं देवराजः योगराजः कृष्णराजः युवराजः यदा पूर्वम् एक पदं योजयामः समस्तपदं भवति चेत् तद् अकारान्त प्रातिपदिकं भवति ये सर्वं यदा वयं समासं पठामः तदा वयम् अवगच्छामः अग्रिमचक्रे अस्तु चिन्तां मां करोतु इति मन्त्री उक्तवान् मन्त्रिणः सान्त्वनवचसा सान्त्वनवचसा तृतीयविभक्ति वचसा तुष्टः राजा सन्तुष्टः राजा दुःखं परित्यज्य उदतिष्ठत् उत् अतिष्ठत् सन्धिकरणात् उदतिष्ठत् उत्थितवान् इति अर्थे अन्यैः राजभिः सख्यं विधाय सख्यं प्राप्य पुनरपि युद्धं कृतवान् स्वीयं राज्यं प्रतिप्राप्तवान् स्वीयं राज्यम् इति स्वकीयं राज्यं प्रतिप्राप्तवान् साहाय्यकृभ्यः राजभ्यः ये राजानः साहाय्यं कृतवन्तः किल तेभ्यः साहाय्यकृभ्यः राजभ्यः सर्वं चतुर्थी बहुवचनं प्रभूतम् उपायनादिकं दत्वा उपायनं पारितोषिकानि धनं सर्वं दत्वा तान् तोषितवान् तुष् तुष् सन्तोष तुष् सन्तोष तोषितवान् मन्त्रिणा सह सुखेन चिरं राज्यपालनं च कृतवान् चिरम् इत्युक्ते बहुकालं चिरं बहुकालं राज्यपालनं कृतवान् इदानीं पाठः समाप्तः अत्र किमपि सन्देहः पृच्छतु प्रभूतम् इत्युक्ते कः अर्थः बहु अधिकम् इत्यर्थः प्रभूतं धनं बहु किञ्चित् स्वल्पेन न अधिकं ददाति प्रभूतम् अस्तु अनन्तरम् अन्य महोदय अत्र पुनः प्राप्तये मध्ये प्राप्तुम् इति अर्थं सूचयति वा विनष्टस्य राज्यस्य पुनः प्राप्तये उपायं प्राप्तिनिमित्तम् उपायं चिन्तयाव इति अर्थे भवति प्राप्तिनिमित्तम् उपायं चिन्तयाव आचार्य अभीष्टं इत्युक्तं किम् इष्टम् इत्युक्ते इष्टं यत् इष्टं तत् सर्वम् अस्तु अस्तु सान्त्वनमनसा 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 अस्ति वा अत्र वचसा वा मनसः वा वचसा एव अस्ति महोदय वचसा एव भवितुम् अर्हति सान्त्वनवचसा तमिळ् सान्त्वनवचसा तमिळ् भाषायामपि अस्ति किल शान्तं शान्तनं चिन्ता मास्तु ये सर्वं भवति किमपि दुःखं भवति चेत् वयं किं वदामः तदेव सान्त्वनं न चिन्ता मास्तु सर्वं सम्यक् भवति सम्यक् वदति किल तदेव सान्त्वनवचनं धन्यवादः आचार्य किञ्चित् एतत् सर्वं भवती तु वैद्यः अस्ति किल
कोऽपि रोगेण पीडितः अस्ति चेत् भवती किं वदति अरे भवतः ये पीडा भवति कष्टं भवति अतः 10 दिनानि अत्र स्थातव्यानि सर्वं वदति वा न आचार्य अस्तु शीघ्रं सम्यक् भवतु अहमस्मि किल इति वदति किल तदेव सांसोवचसा अस्तु आचार्य धन्यवादः अनन्तरं महोदय महोदय प्रति प्राप्तवान् इत्युक्ते पुनः प्राप्तवान् इति अर्थः वा? आम् आम् पुनः धन्यवादः। प्रतिगमनं गमनं प्रतिगमनं महोदय सख्यं विधाय पुनरपि इत्युक्ते सख्यं विधाय पुनः अपि वयम् इदानीं पूर्वम् एकं युद्धम् अभवत् एषः तु पराजितः इदानीं सर्वमित्राणि तेषां सम्पर्कं कृत्वा तेषां साहाय्येन पुनः एकं युद्धं कुर्मः इत्येव पुनरपि युद्धं करिष्यामः पुनः युद्धं पुनरपि पुनः अपि सन्धिकारणात् पुनरपि भवति पुनः अपि युद्धं करिष्यामः अनन्तरं महोदय विलपन्तम् इति पदस्य प्रातिपदिकं किं? विलपन् तद् शत्रु धन्यवादः विलपन् गच्छन् पठन् लिखन् तादृशं विलपन् धन्यवादः पुल्लिङ्गप्रातिपदिकं तद् शत्रन्तम् अत्र भगिनी उक्तवती किल तत्र सख्यं विधाय तत्र विधाय इत्युक्ते कृत्वा इति अर्थं न दत्तं विधाय इति एस्टाब्लिश् इति अर्थे भवति ओ एस्टाब्लिश् विधाय कृत्वा एव किन्तु सामान्यतया आङ्ग्लभाषायां वदामः चेत् एस्टाब्लिश् इति अर्थे भवति विधाय ओ सख्यं विधाय एस्टाब्लिश् सख्यं तन्निमित्तं यानि कार्याणि करणीयानि तानि करणीयानि ओ अस्तु इति अर्थे भवति तस्य धातु धा भवति वा महोदय? तस्य? विधाय विधाय दा अस्तु वि उपसर्गः अस्तु महोदय। तद् विधाय ल्यप् अग्रे गच्छामः वा? इतोपि किमपि पदस्य ज्ञानम् आवश्यकम् इति अस्ति वा यत्र कुत्रापि? सामान्यपदानि एव बहु क्लिष्टपदानि न सन्ति अस्तु इदानीं वयम् अग्रे गच्छामः अभ्यासः तत्तत् संज्ञाकं गीताश्लोकं परिशील्य कोष्टकात् युक्तं रूपं चित्वा रिक्तस्थानं पूरयत अत्र अस्माकं चाय्स् अस्ति प्रथमं डैशे आत्मानम् उद्धरेत् अत्र आत्मा आत्मने आत्मना श्लोकः 6.5 षष्ठ अध्याये पञ्चमश्लोकः अत्र सर्वं दत्तमस्ति 6.5 इत्युक्ते प्रथम अध्यायं सूचयति द्वितीयसङ्ख्या श्लोकसङ्ख्यां सूचयति अनन्तरम् आत्मना एकवारं यद् पश्यामः चेत् तत्र लिखितमस्ति आत्मना आत्मानम् उद्धरेत् अतः आत्मना शुद्धम् अनन्तरम् इमे देहाः अन्तवन्तः अन्य पदानि सन्ति अन्तवन्तः एव शुद्धम् अशुद्धपदं किमर्थं पठामि सर्वम् अस्ति अत्र अस्माकं भ्रमणार्थम् अशुद्धपदानि अपि दत्तानि अत्र संख्या अपि दत्तमस्ति अत्र पश्यामः चेत् अन्तवन्तः इमे देहाः अन्तवन्तः अस्माकं देहः अस्ति किल सर्वम् अन्तवन्तः अन्तवत् तकारान्तः एव अन्तवन्तः अतः सर्वं नष्टं भवति एव शरीरं नष्टं भवति इत्येव इमे देहाः अन्तवन्तः शाश्वतं नास्ति अनन्तरं योगः डैश् कौशलम् अत्र कर्मसु योगः कर्मसु कौशलं कर्मसु कर्म सप्तमी बहुवचनं कर्मसु कौशलम् अनन्तरं डैश् शान्तिः नास्ति अभावयतः अभावयतः शान्तिः नास्ति भाव इति चिन्ता अचिन्तयतः शान्ति अभावयत् तकारान्तप्रातिपदिकम् अभावयतः शान्तिः नास्ति षष्टि अभावयतः तस्य शान्तिः न भवति अनन्तरं यः सम्यक् न चिन्तयति किमपि कार्यं करोति तस्य
शान्तिः कुत्र मिलति? न मिलति। सर्वं भगवान् श्रीकृष्णः वदति 2.66। अनन्तरं यः इन्द्रियाणि डैश नियम्य आरभते सः विशिष्यते। यः मनसा यः क्षम्यतां इन्द्रियाणि महोदय, अभावयतः इति पदस्य अर्थः स्पष्टं नास्ति। अभावयतः इति पदस्य अर्थः स्पष्टं नास्ति। भाव अभाव भावना एतत् सर्वं चिन्तनविषयः। अभावयतः इत्युक्ते ते किमपि न चिन्तयन्ति। प्रातिपदिकम् अभावयत् अभावयतः षष्ठी एकवचनम्। अस्तु, ते किमपि चिन्तां न कुर्वन्ति। अनन्तरं ये मनसा तद् अभवत्। यः इन्द्रियाणि मनसा नियम्य आरभते सः विशिष्यते। यः मनसा नियम्य अनन्तरं नियम्य अत्र नियम्य इत्युक्ते निधाय वा? न यम् यमः किं करोति? कंट्रोल। नियम्यते सर्वं यथा करणीयं तथा। यथा काले अस्माकं प्राणः गन्तव्यः तदा एव गच्छति किल। तस्य नामस्य अर्थः एव टु कंट्रोल इति अर्थः वा? आम्, यमः इत्युक्ते कंट्रोल। धनं दत्वा यदा अहं बहु धनिकः अस्मि किञ्चित् एकवारं परोल् ददातु इति पृच्छते ददाति वा? न ददाति। अहं महान् पण्डितः एकघण्टा ददातु इति ददाति वा? तेन कारणेन तस्य नाम यमः। सर्वं नियतरीत्या कार्यं करोति सः यमः। अस्माकं तु यमः इत्युक्ते भीतिः भवति। यः यमः भवति सः उत्तमः, नियतरीत्या कार्यं करोति इति अर्थः। अस्तु। अनन्तरं ये डैश मे मतं न अनुतिष्ठन्ति तान् डैश नष्टान् विद्धि। विद्धि इति जानातु। ये अभ्यसूयन्तः, अत्र दत्तमस्ति पदत्रयं, तस्मात् अभ्यसूयन्तः इति चयनं कुर्मः। एतत् सर्वम् अत्र गीताश्लोके अस्ति। ये अभ्यसूयन्तः मे मतं नानुतिष्ठन्ति तान् अचेतसः नष्टान् विद्धि। अत्र अभ्यसूयन्तः ये असूयां प्रकटयन्ति। अभ्यसूयन्ते असूयायुक्तः, असूया इष्टाः, असूया येषां हृदये अस्ति। अभ्यसूयन्तः मे मतं न अनुतिष्ठन्ति। मम मतं मम चिन्तनं ते न अनुसरन्ति। केन कारणं? तावत् तेषां मनसि असूया अस्ति। तान् अचेतसः नष्टान् विद्धि। चेतस ते तान् नष्टान्, ते चेतस् नास्ति, अतः अचेतसः। चेतस् प्रातिपदिकम्, अचेतसः नष्टान् विद्धि। ते सर्वे नष्टाः एव भवन्ति। अत्र अचेतसः, अनन्तरम् अचेतांसि, अचेतेषु, अचेतसः एव शुद्धम्। अनन्तरं महोदय, अभ्यसूयन्तः अपि तकारान्त शब्दं वा? अभ्यसूयन्तः, अभ्यसूयत्, अभ्यसूयत् तकारान्त। महोदय, मरुत् शब्द अनन्तरं तादृशं पचत् अथवा ये अभ्यसूयत् शब्द किञ्चित् भेदमस्ति वा प्रथमा विभक्ति? न, अहं किं करोमि, सर्वं अनन्तरं रूपाणि प्रेषयामि। पूर्वम् अहं प्रेषितवान् किल, तदा नूतनपदानाम् एतत् रूपाणि अहं प्रेषयामि। परन्तु मरुत् शब्दे मरुतः एव अस्ति, नकारान्त मध्ये न अस्ति। भगिनी, केवलम् एकशब्दं स्वीकृत्य वयं कर्तुं मरुत् शब्दः अस्ति। अनन्तरं भवत् शब्दः अपि तकारान्तः एव, मरुत् शब्दः अपि तकारान्तः एव। द्वयमपि समानं गच्छति वा? न गच्छति। न। अतः अहं प्रेषयामि।
वयं कुत्र स्मः? आचार्य आ, नानुतिष्ठन्ति न अनुतिष्ठन्ति आ, आ, मे मतं नानुतिष्ठन्ति तान् आ। इत्युक्ते न अनुतिष्ठन्ति इति न न आचरन्ति इति अर्थे भवति। तावदेव। धन्यवादः। ज्ञानिनः ज्ञानं नित्यवैरिणा कामेन आवृत्तं भवति। अत्र ज्ञानिनः ज्ञानिनः सर्वम् अस्ति। ज्ञानिनः शुद्धं, ज्ञानिनः ज्ञानं षष्ठी एकवचनं। प्रकृतिसम्भवाः गुणाः अव्ययं डैश् निबध्नन्ति, देहिनं निबध्नन्ति, देहिनं देहिन् देहिनम्। अनन्तरम् अत्र 14.5 श्लोक 15 इति दोषेण दत्तमस्ति मम पुस्तके। श्लोकसङ्ख्या 14.5 पञ्चमश्लोकः 14 अध्याये। सर्वस्य चाहं सन्निविष्टः हृदि, सर्वस्य चाहं हृदि सन्निविष्टः। हृदि इत्युक्ते हृदये, हृदि हृदि। अनन्तरं यद्दानं दीयते तत् सात्विकम्, अनुपकारिणे, अनुपकारिणे शुद्धमत्र, अनुपकारिणे यद्दानं दीयते तत् सात्विकम्। यः उपकारं करोति तस्य कृते किमपि ददाति चेत् तत् व्यापारः। मम किमपि उपकारं न कृतवान्, तस्य कृते अहं ददामि चेत् तदेव दानम् इति भगवान् श्रीकृष्णः वदति। तद् सात्विकदानम् इति वदति। अज्ञान वदतु। हृदि इत्यस्य प्रातिपदिकं हृद् वा? हृद्। अनन्तरम् अज्ञानसम्भूतं संशयं चिन्ति, चिन्ति इति चेतनं कुर्वन्ति। तत्र ज्ञानासीना तृतीया स्वर्ड् इति अर्थे। डैश् अस्म्यक्षरम्, अस्मि अक्षरं, गिराम् अस्मि अक्षरम्, अस्मि अक्षरम्, अहं गिराम्, गिराम् एव शुद्धमत्र। आत्मैव आत्मनः रिपुः। बहूनां जन्मानाम् अन्ते ज्ञानवान् मां प्रपद्यते। बहूनां जन्मानाम् अन्ते ज्ञानवान् मां प्रपद्यते। अस्तु, अतः जन्मानाम् अत्र शुद्धं, पूर्वम् आत्मैव आत्मनः शुद्धं। भवन्तः एकवारं पूरयन्तु। अनन्तरम् एतत् श्लोकं पश्यन्ति चेत् भवन्तः अवगच्छन्ति एव। पुनः अत्र द्वितीय अभ्यासः, अर्धवाक्यद्वयं योजयित्वा एकं वाक्यं लिखत। पुनः भगवद्गीतातः पूर्णतया पद्यरीत्या नास्ति, किञ्चित् परिवर्तनं, पदपरिवर्तनं कृतवन्तः। अनन्तरं सर्वम् एकपङ्क्तितः कट् कृत्वा अथवा एकश्लोकतः कट् कृत्वा आनीतवन्तः। अतः योजनीयं। पृच्छामि मां धर्मसम्मूढचेताः, पृच्छामि मां धर्मसम्मूढचेताः। अहं योजितवान्। पृच्छामि माम् एकमध्ये अस्ति, अनन्तरं धर्मसम्मूढचेतः चतुर्थमध्ये अस्ति। अहं पूर्वम् एतत् पुस्तकं स्वीकृत्य एकैकं दृष्टवान्। अत्र सर्वम् अस्ति एव, मेलनम् अस्माकं सामान्यविषयः एव, एतस्य अर्थज्ञानमपि न आवश्यकम्। नरः यथा नवानि वासांसि गृह्णाति, तेहि तथा नवानि शरीराणि संयाति। कर्मण्येव अधिकारस्ते मा फलेषु कदाचन। आत्मना कुत्र आत्मानम् उद्धरेत्, आत्मना आत्मानम् उद्धरेत्। यज्ञेन प्रसविष्यध्वम् एषः वः इष्टकामदुक् अस्तु। अनन्तरं यज्ञशिष्टाशिनः सन्तः सर्वकिल्बिषैः मुच्यन्ते। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। युक्तः विद्वान् कर्मसङ्गीनां बुद्धिभेदं न जनयेत्। अकृष्णविदः मन्दान्
कृष्णविद न विचालयेत् स्वधर्मे निधनं श्रेयः परधर्म भयावहः पाप्मानं प्रजहिह्येनं ज्ञान विज्ञान नाशनम् इमम् अव्ययं योगम् अहं विवस्वते प्रोक्तवान् जन्म कर्म च मे दिव्यं यः वेत्ति सः मामेति समिद्धः अग्निः एदांसि भस्मसात् कुरुते योगिनः संगं त्यक्त्वा आत्मशुद्धये कर्म कुर्वन्ति। अत्र पश्यामः चेत् अलन्तशब्दाः सन्ति। अत्र प्रथम अत्र पाप्मानम् इत्युक्ते कः अर्थः? कुत्र? पाप्मानं प्रजहिह्येनम्। अत्र पाप्मानम् इति बहुत्र अहं श्रुतवती तत् पदं। पापः पाप्मानं प्रजहिह्येनं तद् किं ज्ञान विज्ञान नाशनं ज्ञान विज्ञान नाशनं पापं पाप्मानम् इत्युक्ते पाप एव पाप एव पाप्मानं जहि जहि जहल् जहल् इत्युक्ते त्यजतु अथवा नाशं करोतु इति अर्थः भवति। अस्तु अत्र अलन्तपदानि इति पश्यामः चेत् वासांसि कर्मणि प्रथमस्तम्भे तद् अस्ति तद् अहं पठामि अनन्तरं द्वितीयस्तम्भे विद्यमान हलन्तपदानि पठामि। प्रथमस्तम्भे द्वितीयमध्ये अस्ति वासांसि अनन्तरं कर्मणि अनन्तरम् आत्मना यज्ञशिष्टाशिनः यज्ञे यत् अवशिष्टं भवति तद् ये खादन्ति ते अश्नाति दिव्यान् अश्नाति इति खादति इति अर्थे भवति। यज्ञशिष्टाशिनः ये यज्ञ अवशिष्टं खादन्ति ते सन्तः महान्तः साधवः। अनन्तरं मम वर्त्मन् विद्वान् अकृष्णविद् अकृष्णविद् अपण्डितः सः न अज्ञानी इत्यर्थः अकृष्णविद्। अनन्तरं श्रेयः श्रेयस् श्रेयः हि एनम् एनम् एतत् शब्दस्य एनं भवति द्वितीयाविभक्ति एकवचने। अनन्तरम् इदं शब्दस्य अपि पुल्लिङ्गे द्वितीयाविभक्ति एकवचने एनं भवति। इदं शब्द अथवा एतत् शब्द पुल्लिङ्गे द्वितीयाविभक्ति एकवचनम् एनम् इमम् इमं पुनः इदं शब्दः इमं भवति। अनन्तरं द्वितीयाविभक्ति अयं बालकः इमं बालकं पुल्लिङ्गे इमं द्वितीयाविभक्ति एकवचनं भवति। इमं केवलं पुल्लिङ्गे द्वितीयाविभक्ति एकवचनम् इमं बालकम् आह्वय। अनन्तरं जन्म कर्म तावदेव। अनन्तरं द्वितीयपङ्क्तिमध्ये इष्टकाम दुःख दुःख प्रातिपदिकम् इष्टकाम दुःख तर्हि दु अल्पप्राण दोहनं करोति किल दुःख एतत् सर्वं ददाति इति अर्थे। किन्तु अत्र बहु प्राणपरिवर्तनमपि भवति। दुःख कुत्रचित् दुःख इति भवति प्रथमाविभक्ति एकवचने दुःख इति भवति दुःख एव तत्र प्राण महाप्राण भवति दकारः एतत् सर्वं भवति। अत्र अहं प्रेषयामि। अत्र महाप्राणदकारः भवति अनन्तरम् अल्पप्राणदकारः अपि भवति मृदु। प्रातिपदिकम् इष्टकाम दुः आत्मानम् आत्मा धर्मसम्मूढचेताः चेतस् देहि देहिन् अப்புறம் कर्मसङ्गीनां कर्मसङ्गिन् कर्मसङ्गीनां कर्म विषये आसक्तिः अस्ति ते कर्मसङ्गी। इदानीं सङ्गी सङ्गी इति वदन्ति किल सङ्गी इति आसक्तिः अस्ति तत् सङ्गे आसक्तिः अस्ति कर्मसङ्गिनां। कृष्णविद् ज्ञानी अकृष्णविद् इत्युक्ते अज्ञानी कृष्णविद् इत्युक्ते ज्ञानी। अनन्तरं ज्ञान विज्ञान वेति विवस्वते विवस्वत् विवस्वान् विवस्वत् प्रातिपदिकं विवस्वान् भवति। पुनः आत्मा कर्म एदांसि एदांसि बहुवचनं
अत्र एदः भवति एकवचने एतद् इन्धनं फ्यूयल् एदांसि एदः एदसि एदांसि भस्मसात् कुरुते भस्मसात् अव्ययं तकारान्तः अव्ययं भस्मसात् कुरुते अस्तु इदानीं ज्ञानी शब्दस्य तृतीय अभ्यासः ज्ञानी शब्दस्य उचितानि रूपाणि प्रयुज्य एतानि वाक्यानि रिक्तस्थाने लिखत ज्ञानिन् अनन्तः आनन्दः अस्ति कोऽपि वदति वा अत्र किं शुद्धं वाक्यम् एकवाक्यं रचयति वा अत्र ज्ञानिनि अनन्तः आनन्दः अस्ति उत्तमं सप्तमी ज्ञानिनि अनन्तः आनन्दः अस्ति सर्वं समर्पयामि ज्ञानिने सर्वं समर्पयामि उत्तमं चतुर्थी ज्ञानिने सर्वं समर्पयामि उपसर्पामि ज्ञानिनं उपसर्पामि ज्ञानिनम् उपसर्पामि उत्तमम् अनन्तरं सुखी अस्ति उपसर्पामि इत्युक्ते कः अर्थः समीपे गच्छति उपसर्पामि समीपे गच्छति अथवा गच्छामि इति अहं समीपे गच्छामि ज्ञानिनं समीपे गच्छामि अनन्तरं सुखी अस्ति ज्ञानी सुखी अस्ति उत्तमं सः चर्चां करोमि ज्ञानिना सह चर्चां करोमि उत्तमं केन कारणेन सः अस्ति इति कारणेन तृतीया विभक्ति शुद्धं ज्ञानं सम्पादयामि ज्ञानं सम्पादयामि इदानीं ज्ञानिनः विभक्ति का पंचमी भवितव्यं ज्ञानिनः ज्ञानितः इति अर्थे ज्ञानिनः ज्ञानं सम्पादयामि पुनः ज्ञानम् अपारं ज्ञानिनः षष्ठी अत्र षष्ठी ज्ञानिनः ज्ञानम् अपारं बहु उत्तमं भवन्तः इदानीं पण्डिताः एव चतुर्थः उपनिषत् शब्दस्य उचितानि रूपाणि प्रयुज्य एतानि वाक्यानि रिक्तस्थाने लिखत उपनिषत् अत्र दत्तमस्ति उपनिषत् ऋषिभिः प्रकटिता उपनिषद् अत्रापि सप्त विभक्तिरूपाणि आवश्यकानि तावदेव अनन्तरं पाठनं तत्र प्रचलति तत्र किं शुद्धं भवितुमर्हति उपनिषदः षष्टि उपनिषदः पाठनं तत्र प्रचलति सर्वे इच्छन्ति उपनिषदं द्वितीया विभक्ति किम् इच्छन्ति सर्वे उपनिषदं सर्वे इच्छन्ति आत्मज्ञानम् अस्ति सप्तमी कुत्र आत्मज्ञानम् अस्ति उपनिषदि आत्मज्ञानम् अस्ति सह गीतायाः अपि पठनं भवतु उपनिषदा सह गीतायाः अपि पठनं भवतु उत्तमं विदेशीयाः स्पृह्यन्ति उपनिषदे केन कारणेन चतुर्थी रोचते तादृशमेव यदा रोचते चतुर्थी स्वीकरोति तादृशमेव स्पृह् अपि चतुर्थी स्वीकरोति उत्तमम् अनन्तरं ज्ञानं प्राप्य सः सन्तुष्टः उपनिषदः पञ्चमी उपनिषदः ज्ञानं प्राप्य सः सन्तुष्टः पञ्चमी भवति उत्तमं सम्यक् इदानीम् अग्रे गच्छामः इदानीं पञ्चमः पाठस्य आधारेण एतत् कथनं शुद्धम् उत अशुद्धम् इति आवरणे चिह्नं कुरुत पाठस्य आधारेण एतत् कथनं शुद्धम् उत अशुद्धम् इति आवरणे चिह्नं कुरुत टिक् करोतु बहु सुलभं भवन्तः एव वदन्तु राजा नीतिमान् आसीत् तत्र दत्तमस्ति महोदय अशुद्धं
शुद्धम मंत्री अविवेकी आसीत् अशुद्धम अशुद्धम राज्यं सर्वसम्पदा अनुगृहीतम् आसीत् शुद्धम शुद्धम सर्वदिशः अपि जनाः तत्र आगच्छन्ति स्म शुद्धम उत्तमं राजा अकस्मात् प्रवृत्ते युद्धे जयं प्राप्तवान् अशुद्धम अशुद्धम परिश्रमेण कर्मणा धीमन्तः अभीष्टं साधयन्ति शुद्धम शुद्धं महत् कष्टम् आपतितम् इति मन्त्री अवदत् अशुद्धम शुद्धम शुद्धं वा अशुद्धम अशुद्धमेव मन्त्री कुत्र कदा उक्तवान् महत् कष्टम् आपतितम् इति मन्त्री न वदत् राजा मन्त्रिणं प्रति सान्त्ववचनांसि उक्तवान् अशुद्धमेव राजा मन्त्रिणा सह सुखेन राज्यपालनं कृतवान् शुद्धं तदनन्तरं जयप्राप्तिः तद् पूर्वमपि सुखेन अनन्तरमपि सुखेन जीवितवान् राज्यपालनं कृतवान् आपदि मन्त्री राजानं त्यक्तवान् अशुद्धम् अतः सम्यक् भवति इदानीं किमपि सन्देहः अस्ति चेत् पृच्छतु सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्री गुरुभ्यो नमः हरिः ॐ